गणाधिपतये नमः। विदिता किल शास्त्रसुधा जलदे महितोपनिषत्कथिता धनिदे हृदये कलये विमलं शरणं भवशङ्करदेशिकमे शरणं करुणावरुणालय पालय मं भवसागरदुःखविदूनहृदं रचया किल दर्शनतत्त्वविदे भवशङ्करदेशिकमे शरणं भवता जनता सुहिता भविता निजबोधविचारणचारुमते खलयेश्वर जीव विवेकविधं भवशङ्करदेशिकमे शरणं भवयव भवानिति मे नितरं समझायति चेतसि कौतुकिता मम वारय मोहमहाजलधिं भवशङ्करदेशिकमे शरणं सुकृते दुःकृते बहुता भवितो भविता समदर्शनलालसत अतिधीनमिमं परिपालय मं भवशङ्करदेशिकमे शरणं जगतीमवितुं कलिताकृतयो विचरन्ति महासच्चलतः अहिमां श्रीवात्र विभासि गुरु भवशङ्करदेशिकमे शरणं गुरुपुङ्गवपुङ्गवकेतनते समतां मयतां नहि कोऽपि सुधीः शरणागतवत्सले भवशङ्करदेशिकमे शरणं गुरुपुङ्गवपुङ्गवकेतनते समतां मयतां नहि कोऽपि सुधीः शरणागतवत्सले तत्त्वनिधे भवशङ्करदेशिकमे शरणं विदिता न मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरु धृतमिविधे कृपां सहजं भवशङ्करदेशिकमे शरणम्।